दशकं 35 अनुग्रहवैचित्र्यम् भाग्योदये त्रीणि भवन्ति नूनं मनुष्यता सज्जनसङ्गमच्च त्वदीयमाहात्म्यकथाश्रुतिश्च यतः पुमांस्त्वत्पदभक्तिमेति ततः प्रसीदस्य किलार्थकामान् भक्तस्य यच्छस्य भयं च मातः क्षमां कृताङ्गस्सु करोषि चार्योरन्योन्यवैरं शमयस्य नीह दुष्कीर्तिभीत्या पृतया कुमार्या त्यक्तं तटिन्यां सुतमर्कलब्धं सम्प्रार्थिता त्वं परिपालयन्ती प्रादर्शयस्वं करुणाप्रवाहं सुतान् कुरुक्षेत्ररणे हतान् स्वान् दिदृक्षवे मातृगणाय कृष्णः सम्प्रार्थितस्वत्करुणाभिषिक्तः प्रदर्श्य सर्वान् समतोषयच्च वनिक् सुशीलः खलु नष्टवित्तो व्रतं चरन् प्राङ्नवरात्रमार्यः त्वां देवी सम्पूज्य दरिद्रभावान् मुक्तक्रमात् वित्तसमृद्धिमाप देवद्रुहो देविरने त्वयैव दैत्या हता गर्हितधर्मशास्त्राः प्रह्लादमुख्यानसुरान् स्वभक्तान् देवां च सन्त्यक्तरनानकार्षीः पुरन्दरे पापतिरोहिते तत्स्थानादिरूढान्नहुषात् स्मरार्थात् भीता शची त्वां परिपूज्य दृष्ट्वा पतिं क्रमात् भीतिविमुक्तिमाप शप्तो वसिष्ठेन निमिर्विदेहो भूत्वापि देवी त्वदनुग्रहेण ज्ञानं परं प्राप निमे प्रयोगान् निमेषिनो जीवगणा भवन्ति हा भार्गवा लोभविकोपचित्तैः प्रपीडिता हैहयवंशजातैः हिमाद्रिमाता भवतीं प्रपूज्य प्रसाद्य भीते खलु मुक्तिमापुः दस्रौ युवानां च्यवनं पतिं च समानरूपानभिदृश्य मुक्ता सती सुकन्या तव संस्मृताया भक्त्या प्रसादात् स्वपतिं व्यजानात् सत्यव्रतो विप्रवधूं प्रसह्य हर्ता निरस्तो जनकेन राज्यात् वसिष्ठशब्दोऽपि तव प्रसादात् राज्येऽपि शिक्तोददिवं गतश्च हा हा हरिश्चन्द्र नृपो विपत्सु मग्नः शताक्षीं परदेवतां त्वां संस्मृत्य सद्यस्व विपन्निवृत्तः कारुण्यतस्ते सुरलोकमाप अगस्त्यपूजां परिगृह्य देवी विभासि विन्ध्याद्रिनिवासिनी त्वं द्रक्ष्ये कदा त्वां मम देहि भक्तिं कारुण्यमूर्ते सततं नमस्ते। ॐ श्रीमात्रे नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते।